अस्तु तर्हि चंदा भगिनी प्रथमश्लोकं वदति वा? पठामि संस्कृतं नित्यं। म्यूट् मध्ये अस्ति भवती। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। शिवमहोदय द्वितीयं श्लोकम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक्। दीप्ति भगिनी तृतीयं श्लोकम्। म्यूट् मध्ये अस्ति दीप्ति भगिनी। आम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अस्तु सम्यक्। कुन्वर चतुर्थं श्लोकम्। हिंदू धर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्ति समन्वितम्। सम्यक्। तर्हि गतसप्ताहे यत् वयं पठितवन्तः तद् अवगतवन्तः। तत्र प्रश्नः अस्ति वा? वयं तत्र प्रयोगविषये तत्र पठनं आरब्धवन्तः। प्रयोगः इत्युक्ते किं? तत्र कर्मणि कर्तरि प्रयोगः। तत्र वाक्यानि उक्तवन्तः वयं सर्वे। अनन्तरं तस्य प्रयोगपरिवर्तनं कर्मणि प्रयोगे वाक्यपरिवर्तनं कर्तुं प्रयत्नं कृतवन्तः, परन्तु समयः नासीत्। तत्रैव वयं त्यक्तवन्तः आस्म। तत्सर्वं स्मरन्ति वा? तत्र कर्तरि प्रयोगः इत्युक्ते तत्र क्रियापदं भवति, कर्तृपदं भवति, कर्मपदं भवति। इत्युक्ते सकर्मकधातूनां तत्र। अनन्तरं ये तत्र आरम्भे अकर्मकधातूनां वाक्यानि वक्तुं प्रयत्नं कृतवन्तः, उक्तवान् मास्तु इदानीम् इति। सर्वे कर्मपदसहितं वाक्यम् उक्तवन्तः। इत्युक्ते सकर्मकानां धातूनां क्रियापदानि एव तत्र तेषामेव उपयोगं कृत्वा भवन्तः कर्तरिप्रयोगे वाक्यानि उक्तवन्तः। इदानीं मम पुरतः एषः तत्र सङ्गणकं करोति। बिल्लु आगतवान् अस्ति। मार्जालः अत्र अस्ति। अनन्तरं शुनकः शय्यायाम् अस्ति। तवपि संस्कृतं पठितुम् इच्छतः। अस्तु। तयोः मध्ये मैत्रीभावः अस्ति। बहु मैत्रीभावः। एषः बिल्लु चिन्तयति सा शुनकी एतस्य आण्ट् इति तथैव चिन्तयति। कुमारिल भट्टस्य पक्षी संस्कृत श्लोकाः अवदत् एते तु संस्कृत अवगच्छन्ति तावदेव न वदन्ति। मण्डन मिश्र। अस्तु तर्हि तत्र यत् पठितवन्तः तत्र तु भवतां सन्देहः इत्यादिकं कोऽपि नास्ति किल? अस्ति वा? नास्ति। अस्तु तर्हि वयम् अग्रे सरामः। गतसप्ताहे एतत् वाक्यम् उक्तवन्तः स्मरन्ति वा? तदेव वाक्यम् उक्त्वा तत्र कर्मणि प्रयोगे तस्य परिवर्तनं करणीयम् इदानीम्। अस्तु वा?
सो कर्मणि प्रयोगः इत्युक्ते तत्र किं भवति उदाहरणं शैलश्री भगिनी अत्र नास्ति तस्याः वाक्यमेव वयम् उदाहरणरूपेण स्वीकृतवन्तः परन्तु सा तु नास्ति अस्तु ज्योति भगिनी भवत्याः वाक्यं किम् आसीत् माता पुत्रं वदति कर्तरि प्रयोगे मात्रा पुत्रः उच्यते अथवा उद्यते उद्यते इति सम्यक् सो तत्र कर्तरि प्रयोगः तस्य परिवर्तनं कर्मणि प्रयोगे अभवत् मात्रा पुत्रः उच्यते इति भवति तत्र यथा कर्तरि प्रयोगे वयं किम् उक्तवन्तः लक्षणानि कानि त्रीणि क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च इति आसीत् तत्र द्वितीयं लक्षणं कर्तृपदं प्रथमा विभक्तौ भवति कर्तरि प्रयोगे कर्मपदं द्वितीया विभक्तौ भवति इति उक्तवन्तः इदानीं प्रयोगपरिवर्तनं कृतवन्तः कर्मणि प्रयोगे वाक्यमस्ति अत्र मात्रा पुत्रः उच्यते इति अस्ति अत्र किं भवति क्रियापदं कर्मपदम् अनुसरति पुरुषे वचने च इति भवति तदेव प्रथमं लक्षणं कर्मणि प्रयोगे प्रथमं लक्षणं किं क्रियापदं कर्मपदम् अनुसरति कर्तरि प्रयोगे कर्तृपदम् अनुसरति अत्र कर्मपदम् अनुसरति इत्युक्ते किम् इदानीं माता पुत्रं वदति इति अस्ति तत्र एकः एव पुत्रः नास्ति वयं चिन्तयामः पुत्रत्रयं चत्वारः पुत्राः इति तत्र किं भवति बहुवचने परिवर्तनं किं भवति ज्योति भगिनी मात्रा पुत्र कर्तरि प्रयोगे कर्तरि प्रयोगे माता पुत्रान् वदति माता पुत्रान् वदति अस्ति सो तत्र तु वदति इति क्रियापदं कर्तरि प्रयोगः तदर्थं माता इति एका एव अस्ति कर्तृपदं तदर्थमेव क्रियापदमपि एकवचने भवति माता इति प्रथमपुरुषे भवति तत्र सूचयति प्रथमपुरुषं तदर्थमेव वदति इति अपि प्रथमपुरुषे भवति रूपम् इदानीं पुत्रः नास्ति एकवचने नास्ति पुत्रान् इति बहुवचने अस्ति बहुवचने परिवर्तनं कृतवन्तः परन्तु क्रियापदस्य तु परिवर्तनं न अभवत् कर्तरि प्रयोगः तत्र माता पुत्रान् वदति इति माता पुत्रं वदति एकवचने पुत्रम् इति तत्र माता पुत्रान् बहुवचने वदति इति सो माता तु वदति कं वदति कान् वदति इति तत्र प्रश्नः तावदेव परन्तु वदति इति यत् क्रियापदमस्ति तद् माता इति यत् कर्तृपदमस्ति तद् अनुसरति पुरुषे वचने च इदानीं प्रयोगपरिवर्तनं जातं तेन किं जातं मात्रा पुत्रः उच्यते इति भवति अथवा मात्रा पुत्राः उच्यन्ते इति भवति तेन किं जातम् उच्यते इति एकवचने यद्भवति तद् कर्मपदम् एकवचने अस्ति तदर्थमेव पुत्रः उच्यते पुत्राः उच्यन्ते इति भवति तर्हि उच्यन्ते इति कथं जानीमः वयम् उच्यते इति जानीमः उच्यन्ते इति कथं जानीमः सो तत्र अस्माभिः वयं परस्मैपदी धातूनाम् अनन्तरं आत्मनेपदी धातूनां च रूपाणि जानीमः वयं सो अत्र द्रष्टुं शक्नुवन्ति वा भवन्तः करपत्राणि सन्ति करपत्रेषु तत्र कथं करणीयं अत्र अस्ति प्रायः द्रष्टुं शक्नुवन्ति किल भवन्तः इदानीं सम्यक् रीत्या सो अत्र तु
वर्धते इति क्रियापदम् उरुध् इति धातुः आत्मनेपदी धातुः अत्र तु कर्तरी प्रयोगे रूपाणि सन्ति वर्धते वर्धेते वर्धन्ते इति आत्मनेपदी रूपाणि भवन्ति परस्मैपदी नामपि यदा कर्मणि प्रयोगे तेषां रूपाणि भवन्ति तानि रूपाणि आत्मनेपदीवत् भवति इत्युक्ते उदाहरणम् उच्यते वदन्तु इदानीं वर्धते इति अस्ति वर्ध तत्र उच्य इति तत्र रिप्लेस् कुर्वन्तु रूपाणि वदन्तु उच्यते उच्येते उच्यन्ते उच्यसे उच्येथे उच्यद्वे उच्ये उच्यावहे उच्यामहे इति एव रूपाणि अस्तु वा इत्युक्ते लट् लकारे तथा रूपाणि भवन्ति तदेव इदानीं चिन्तयामः लट् लकारः नास्ति अन्यः लकारः अस्ति भविष्यत्कालरूपाणि इति चिन्तयामः वर्धिष्यते इति अस्ति तत्र किं लिखामः किं भवति रूपाणि वर्धिष्यते वर्धिष्येते उच्चिष्यते उच्चिष्येते उच्चिष्यन्ते उच्चिष्यसे उच्चिष्येते क्षम्यताम् एकक्षणम् अर्थः तु किं भवति न तथा न भवति हाँ सत्यं सत्यम् उच्चिष्यते उच्चिष्येते उच्चिष्यन्ते उच्चिष्यसे उच्चिष्येथे उच्चिष्यध्वे उच्चिष्ये उच्चिष्यावहे उच्चिष्यामहे इति भवति अवगतम् तो इत्युक्ते आत्मनेपदी रूपाणि यथा भवन्ति तथैव परस्मैपदी धातूनां कर्मणि रूपं तथा भवति गच्छति इति अस्ति गम्यते इति भवति अवगतम् तो परस्मैपदी धातुः भवतु आत्मनेपदी धातुः भवतु तस्य कर्मणि रूपं सकर्मकः धातुः भवति चेत् तस्य कर्मणि रूपम् आत्मनेपदीवत् एव भवति अवगतम् तो तत्र उदाहरणं परस्मैपदी कर्तरी प्रयोगः परस्मैपदी कर्मणि प्रयोगः अथवा भावे प्रयोगः आत्मनेपदी कर्तरी प्रयोगः आत्मनेपदी कर्मणि अथवा भावे प्रयोगः अवगतवन्तः किल अत्र आड् मैन् औट् किम् अस्ति पुनः वदामि परस्मैपदी धातुः कर्तरी प्रयोगः परस्मैपदी धातुः कर्मणि अथवा भावे अनन्तरं चिन्तयामः अस्तु वा कन्फ्यूषन् मास्तु पुनः परस्मैपदी धातुः कर्तरी प्रयोगः आत्मनेपदी धातुः क्षम्यतां परस्मैपदी धातुः कर्मणि प्रयोगः प्रथमं तु धातुः समानः भवतु प्रयोगद्वयं भवतु परस्मैपदी धातुः कर्मणि प्रयोगः कर्तरी प्रयोगः कर्मणि प्रयोगः तथैव आत्मनेपदी धातुः कर्तरी प्रयोगः कर्मणि प्रयोगः अत्र आड् मैन् औट् किम् अस्ति परस्मैपदी कर्तरी रूपम् अस्ति तत्र एव गच्छति पश्यति इति भवति अन्यत्र सर्वत्र इत्युक्ते अन्यत्र तेषु अपि स्थानेषु वर्धते ते तथा भवति अवगतवन्तः आम् क्रियापदानां रूपद्वयमेव परस्मैपदी रूपम् अथवा आत्मनेपदी रूपं तत् इत्युक्ते तत्र गच्छति गच्छतः गच्छन्ति वर्धते वर्धेते वर्धन्ते तथा एकरीत्या बैफर्केशन् एकमेव तत्र मीन् वन् बैफर्केशन् नाम तत्र परस्मैपदी रूपम् अथवा आत्मनेपदी रूपम् इति भवति परस्मैपदी धातूनां कर्तरी प्रयोगे गच्छति गच्छतः गच्छन्ति तथैव रूपं भवति अन्यत्रयं परस्मैपदी कर्मणि रूपम् आत्मनेपदी कर्तरी रूपम् आत्मनेपदी कर्मणि रूपं त्रयमपि वर्धते वर्धेते वर्धन्ते तथा भवति अवगच्छन्ति वा
आम् महोदय। हा इत्युक्ते वयं कर्तरी अथवा भावे अनन्तरं पठामः। कर्तरी वर्तमानकाले प्रथमपुरुषे एकवचनं किम् इति जानीमः, तत् पर्याप्तं। तेन किं कुर्मः, यथा इदानीमेव वयं कृतवन्तः, किं कृतवन्तः इदानीं वयं फैण्ड् एण्ड् रीप्लेस् कृतवन्तः किल। वर्धते, वर्धेते, वर्धन्ते, उच्यते, उच्येते, उच्यन्ते, वर्धसे, वर्धेथे, वर्धध्वे, उच्यसे, उच्येथे, उच्यध्वे, वर्धे, वर्धामहे, वर्धामहे, उच्ये, उच्यावहे, उच्यामहे। अवगतवन्तः वा? आम् महोदय। आम् सर्वे फॉलोइंग अथवा न? आम् आम् महोदय। इत्युक्ते तदेव अहं वदामि, पैटर्न् रेकग्निशन् इति। सो एतेन कदाचित् अस्माकम् एवं भवति, ओह कति रूपाणि सन्ति। उदाहरणं 2000 धातवः, तत्र धातवः 2000, तत्र 2000 धातूनां 10 लकाराः भवन्ति, 10 लकारेषु रूपाणि भवन्ति। कदाचित् उभयपदी अपि भवति, आत्मनेपदी परस्मैपदी, आत्मनेपदी, उभयपदी, रूपाणि द्वयं भवति। 10 लकाराः इत्युक्ते किं, तत्र पुरुषत्रयं वचनत्रयं प्रति लकारम् इत्युक्ते 10 × 3 × 3 90 रूपाणि, प्रति धातु 90 रूपाणि। तत्र उभयपदी भवति चेत् 180 रूपाणि, 180। किमर्थं परस्मैपदी रूपाणि, आत्मनेपदी रूपाणि अपि सन्ति तस्य। इदानीं तद् कर्तरिप्रयोगे अस्ति। इदानीं तत् कर्मणि अथवा भावे प्रयोगे तद् ट्वैस् भवति। इदानीम् उदाहरणं कश्चित् उभयपदी इति चिन्तयामः, यथा क्रू धातुः। तत्र क्रू धातोः तत्र किं भवति तत् पश्यामः। अत्रैव कुत्रचित् अस्ति क्रू धातुः, कुत्र अस्ति, हा अत्रैव आगतम्। एवं करणीयं, हा सुलभम्, अस्तु। सो इदानीं पश्यन्तु, करोति, कुरुतः, कुर्वन्ति इति तत्र रूपाणि सन्ति। करोषि, कुरुतः, कुरुतः, करोमि, कुर्वः, कुर्मः इति परस्मैपदी रूपाणि, परस्मैपदी कर्तरी रूपाणि। तथैव अत्र पश्यामः, तदेव आत्मनेपदी। कुरुते, कुर्याते, कुर्वते, कुरुषे, कुर्याथे, कुरुध्वे, कुर्वे, कुर्वहे, कुर्महे इति तत्र रूपाणि भवन्ति। एतत्तु कर्तरि रूपाणि, उभयपदी अस्ति, तदर्थमेव परस्मैपदी रूपाणि, आत्मनेपदी रूपाणि। इदानीम् अत्र पुनः अत्र गच्छामः। क्रू इति धातुः सकर्मकः, तदर्थमेव कर्मणि प्रयोगः इति भवति। तत्र किं भवति, क्रियते इति भवति, क्रियते, क्रियेते, क्रियन्ते, परन्तु रूपाणि अत्र न सन्ति। किं कुर्मः, तदर्थमेव वर्धते इति अस्ति किल, तत्र गच्छामः। इदानीं भवन्तः वदन्तु क्रिया इति, वर्धते, तत्र क्रिया इति, वर्ध, तत्र क्रिया इति योजयन्तु, वदन्तु रूपाणि। क्रियते, क्रियेते, क्रियन्ते, सर्वे वदन्तु, सर्वे वदन्तु। क्रियते, क्रियेते, क्रियत्वे, क्रियसे, क्रियन्ते, क्रियामहे, क्रियेथे, यत्र यत्र वर्ध इति अस्ति तत्र तत्र क्रिया इति, तत्र तावदेव। क्रिये, क्रियावहे, क्रियामहे इति तत्र आत्मनेपदी, आत्मनेपदी न, तत्र परस्मैपदेः तत्र तद् भवति। परन्तु तत्र कर्मणि प्रयोगे आत्मनेपदी रूपमेव किल, सो तदर्थमेव तत्र एकक्षणं
सो तत्र उभयपदी भवति अपि कर्मणि प्रयोग एकमेव रूपं भवति। किमर्थम्? आत्मनेपदी रूपं किल, तदर्थं। सो इत्युक्ते तस्य रूपम् एकमेव भवति। तेन तत्र किञ्चित् आङ्ग्लभाषा वदामः किल, लिटिल सेविंग ग्रेस इति अस्माकं कृते। सो तत्र 270 रूपाणि भवन्ति, 360 न भवन्ति तत्र। सो परस्मैपदी कर्तरिप्रयोगे रूपाणि, आत्मनेपदी कर्तरिप्रयोगे रूपाणि, अनन्तरं कर्मणि रूपाणि परन्तु आत्मनेपदी तत्र भवन्ति। अवगतं? तत्र तु परस्मैपदी इति न भवति। सो तेन उभयपदी धातुः भवति चेत् तस्य 270 रूपाणि भवन्ति। तत्र दशलकाराः, पुरुषत्रयं, वचनत्रयं। सो 10 times 3 times 3 तत्र किम् अभवत्? 90 अभवत् टाइम्स 3। किमर्थं? परस्मैपदी कर्तरिप्रयोगः, आत्मनेपदी कर्तरिप्रयोगः, अनन्तरं कर्मणि प्रयोगः। अवगतम्? नीरज महोदय वा दीप्ति भगिनी वा? आत्मनेपदे धातूनां कर्तरि प्रयोगः कर्मणि प्रयोगः समान भवति। समान। न कर्तरिप्रयोगः कुरुते, कर्मणि प्रयोगः क्रियते। आत्मनेपदे धातूनाम् अपि क्रियते, सत्यं। वर्धते, कर्मणि प्रयोग अपि वर्धते। वर्ध्यते वर्ध्यते। सो कर्मणि प्रयोगे समानतया यकारः श्रूयते। यकारः वर्धते वर्ध्यते, कुरुते करोति अथवा कुरुते, क्रियते इति यकारः श्रूयते। यकारः श्रूयते चेत् कर्मणि अथवा भावे प्रयोगः इति अवगच्छन्तु। अस्तु वा? इदानीं भावे प्रयोगविषये न चिन्तयामः, किमर्थमित्युक्ते अस्माकं कन्फ्यूषन् भवति। सकर्मकधातूनामेव चिन्तयामः। अस्तु वा? आं महोदय। अस्तु। सो पुनः अहं किं वदामि, भवन्तः पैटर्न रिकग्निशन एव चिन्तयन्तु। ओ मया रूपाणि तत्र पठनीयानि, किं रूपं कदा इत्यादिकं न आवश्यकं। तत्र अत्र यानि तत्र किं वदामः रूपाणि अत्र सन्ति करपत्रे, तत्र वृद्धिति धातुः तस्य रूपाणि, कृ इति धातुः तस्य रूपाणि, गम् इति धातुः तस्य रूपाणि, तानि पर्याप्तानि। तद् पश्यन्तः वयम् अन्येषां सत्यं सर्वदा तथा न भवति, तत्र तत्र अपवादाः सन्ति। अहम् उक्तवान् किल, गणः इति, धातूनां गणशः विभजनं भवति, 10 गणेषु ते विभक्ताः सन्ति इति। तो कदाचित् पश्यति, गच्छति इत्यादीनि क्रियापदानि तु तत्र प्रथम गणे भवन्ति, तत्र भुवादिगणे भवन्ति। तेषां रूपाणि एकरीत्या भवन्ति, परन्तु द्वितीयगणे, तृतीयगणे, चतुर्थे गणे ये सन्ति तेषां रूपाणि किञ्चित् भिन्नानि भवन्ति। उदाहरणं ददाति इति क्रियापदं, तत्र ददति इति बहुवचने भवति लट्लकारे। दद्मः ददामः न दद्मः इति भवति उदाहरणं। सो तदर्थमेव ददामि, अहं ददामि, वयं दद्मः इति भवति तत्र। सो तदर्थमेव तानि रूपाणि भिन्नानि, तद् अस्माभिः ज्ञातव्यं। परन्तु अन्यथा तु सामान्यतया एकवारं एतत् जानीमश्चेत् तत् पर्याप्तं कर्तरि कर्मणि। अवगतं? इदानीं किं कुर्मः, तत्र वयं कर्मणि प्रयोगे लक्षणानि चिन्तयन्त आस्म। प्रथमं लक्षणं भवति किं नीरज महोदय? कर्मणि प्रयोगे प्रथमं लक्षणं किं? क्रियापदः कर्मपदम् अनुसरति। क्रियापदः न, पदं, क्रियापदं कर्मपदम् अनुसरति। पुरुषे वचने च वक्तव्यं। तद् न वदति चेत् अनुसरति किं, कुत्र? तद् वक्तव्यं। चक्रमहोदय, द्वितीयं लक्षणं किम्?
कर्तृपदं तृतीया विभक्त्यां परिवर्तते। विभक्तौ भवति। कर्तृपदं तृतीया विभक्तौ भवति। विभक्तिः इति इकारान्त स्त्रीलिंग शब्दः। सप्तमी एकवचने विभक्तौ इति भवति। अस्तु वा? विभक्त्याम् अपि सम्यक् एव, परन्तु विभक्तौ इति सुलभं भवति। हा, विभक्त्यामपि सम्यक् एव, चिन्ता नास्ति। तृतीया विभक्त्याम् अथवा तृतीया विभक्तौ भवति। अस्तु, तृतीयं लक्षणं किं भवति? कर्मपदविषये भवति। कर्मपदं प्रथमा विभक्त्यां परिवर्तते। प्रथमा विभक्तौ भवति। अस्तु वा? तो तत्र क्रियापदं कर्मपदम् अनुसरति पुरुषे वचने च। कर्तृपदं तृतीया विभक्तौ भवति। कर्मपदं प्रथमा विभक्तौ भवति। यथा मात्रा पुत्रः इति प्रथमा विभक्तौ अस्ति। अथवा पुत्राः इति प्रथमा विभक्तौ बहुवचने भवति। पुत्राः उच्यन्ते, पुत्रः उच्यते इति। अवगतवन्तः वा? क्रियापदमपि अन्यरूपं भवति। परस्मैपदी पदात् आत्मनेपदी रूपं भवति, परन्तु तत् किं वदामः, अंडर्स्टूड रूपेण। तत्र तु स्पेसिफिकली तद् न वदामः, कर्तरि प्रयोग कर्मणि प्रयोग इति। सो एवं त्रीणि लक्षणानि भवन्ति। अस्तु वा? किमर्थमित्युक्ते तत्र रूपं भिन्नमिति न वदामः। किमर्थम्? आत्मनेपदी नामपि भवति किल। उदाहरणं वर्धते इति भवति, तदा किं वदति भवान्? तदा तु वक्तुं न शक्नोति, तत्र रूपं भिन्नं न भवति किल। वर्धते वर्ध्यते, तदर्थं तत्र न गच्छामः। केवलं वर्ध्यते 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 वर्ध्य ध्य। सो तत्र तु द्वयमपि आत्मनेपदी रूपं, तत्र तु परिवर्तनमिति न वदामः। अस्तु वा? सो तदर्थमेव तस्मिन् विषये न वदामः रूपं किम् इति। केवलं कर्तरि रूपं, कर्मणि रूपं, भावे रूपम् इति वदामः, तावदेव। हाँ, पुनः तत्र कर्तरि प्रयोगे रूप लक्षणत्रयं, कर्मणि प्रयोगे अपि लक्षणत्रयं भवति। भवन्तः लिखितवन्तः वा सर्वे? आम् महोदय। लिखितवन्तः किल लक्षणत्रयमपि? आम्। अस्तु, सम्यक्। सो तर्हि इदानीं किम् अस्ति? कर्तरि प्रयोगः इत्युक्ते धातुः कोऽपि भवतु, सकर्मकः धातुः भवतु, अकर्मकः धातुः भवतु, अथवा सकर्मकः धातुः भूत्वा तत्र कदाचित् द्विकर्मकः इति वदामः, सः धातुः भवतु। सर्वेषां धातूनां कर्तरि प्रयोगः भवति एव। अस्तु वा? उदाहरणं भवन्तः अपि उक्तवन्तः, बालकः पुस्तकं पठति, बालकः हसति। पठति इत्यत्र सकर्मकः धातुः, हसति इत्यत्र अकर्मकः धातुः, परन्तु वाक्यद्वयमपि कर्तरि प्रयोगे अस्ति। बालकः पुस्तकं पठति, बालकः हसति। अवगतवन्तः वा? इत्युक्ते सर्वेषां धातूनां, धातुः सकर्मकः भवतु अकर्मकः भवतु, चिन्ता नास्ति, तेषां सर्वेषां धातूनां कर्तरि प्रयोगे वाक्यं भवति। इत्युक्ते कर्तरि रूपं तेषां भवति एव। कर्तरि रूपं नाम पठति, हसति, वर्धते, कुरुते, तथा। अथवा तत्र राजते, राजते, शोभते, एतानि सर्वाणि अकर्मकधातवः, एते सर्वे अकर्मकधातवः एव। अवगतम्? प्रश्नः अस्ति? एतावत्पर्यन्तं यत् पठितवन्तः, वयं किं किं पठितवन्तः? तत्र कर्तरि प्रयोगः त्रीणि लक्षणानि,
कर्मणि प्रयोगः त्रीणि लक्षणानि अनन्तरं वयम् उक्तवन्तः धातुः कोऽपि भवतु सर्वेषां धातूनां कर्तरिप्रयोगे वाक्यं भवति इति। तर्हि कर्मणि प्रयोगः केवलं सकर्मकधातूनामेव कर्मणि प्रयोगः इति वदामः। किं वदामः? सकर्मकधातूनाम् एव। किमर्थं तत्र कर्मपदम् आवश्यकं? कर्मणि प्रयोगः इत्युक्ते कर्म इति अस्ति किल, कर्मणि कर्म, तदर्थमेव कर्मणि प्रयोगः इत्युक्ते सकर्मकः धातूनाम् एव तत्। तर्हि अकर्मकधातूनां भावे प्रयोगः इति वदामः। कर्मपदं न आवश्यकं, भावे प्रयोगः इति वदामः। अकर्मकधातु सर्वेषां धातूनां कर्तरिप्रयोगः भवति, सकर्मकधातूनां कर्मणि प्रयोगः, अकर्मकधातूनां भावे प्रयोगः इति वदामः। अवगतवन्तः वा? उदाहरणं, बालकः हसति, बालकेन हस्यते इति। सो भावे तदेव लिखन्तु, बालकः हसति बालकेन हस्यते इति। तत्र किं वदामः? भावे प्रयोगे तत्र किं भवति? क्रियापदं सर्वदा प्रथमपुरुषे एकवचने एव भवति। प्रथमपुरुषे एकवचने एव भवति। लकारः कोऽपि भवतु, चिन्ता नास्ति। वर्तमानकाले अस्ति चेत् वर्तमानकालः, लट् लकारः। इत्युक्ते कर्तरिप्रयोगः बालकः हसति इति लट् लकारे अस्ति, तदनुगुणं बालकेन हस्यते इति। बालकाः हसन्ति, किं वदामः तदा? बालकैः हस्यन्ते। सर्वदा हस्यन्ते न, हस्यते, सर्वदा प्रथमपुरुषे एकवचने। अवगतम्? अन्य अकर्मकधातूनां तत्र अन्य रूपाणि न भवन्ति तत्र, अस्तु वा? सत्यं टेबल् मध्ये तु प्रायः भवेत्, परन्तु तत् केवलं स्क्वेर् रूट् आफ् -1 इव वर्चुवल्, न आवश्यकं तत्र। अस्तु वा? बालकः हसति बालकेन हस्यते, बालकाः हसन्ति बालकैः हस्यते, बालकैः हस्यते। तो तर्हि भावे प्रयोगः इत्युक्ते क्रियापदं सर्वदा प्रथमपुरुषे एकवचने एव भवति, प्रथमपुरुषे एकवचने एव, अस्तु वा? द्वितीयं लक्षणं भवति कर्तृपदं तृतीया विभक्तो भवति, तावदेव। किमर्थं? कर्मपदं नास्ति किल तत्र, तृतीयलक्षणमेव नास्ति। अवगतम्? इदानीम् एकैकः, इदानीं वयं कर्तरिप्रयोगस्य त्रीणि लक्षणानि, कर्मणि प्रयोगस्य त्रीणि लक्षणानि, भावे प्रयोगस्य लक्षणद्वयम् आहत्य 8 लक्षणानि वयं लिखितवन्तः। एकैकः एकैकं क्रमशः वदतु, अस्तु वा? शिवमहोदय आरम्भं करोतु। कर्तरिप्रयोगस्य प्रथमं लक्षणं किम्? कर्तरिप्रयोगः है न, भवान् लिखितवान् वा? लिखितवान्। पठतु। क्रियापदम् अनुसरति। किम् अनुसरति? क्रियापदं किम् अनुसरति? अस्तु, सरणीकर महोदय भवान् वदतु। म्यूट् मध्ये अस्ति। कर्तृपदं क्रियापदम् अनुसरति। कुत्र, कस्मिन् विषये अनुसरति? अस्तु, चक्र महोदय। पुरुषेषु पुरुषे वचने च। न, सम्पूर्णं वदतु, सम्पूर्णवाक्यं। क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च।
हाँ शिवमहोदय सार्णिकर महोदय सम्पूर्णवाक्यं आम् कुत्र वचने खादितवन्तः वा स्नाक्स् सद्य एतदेव वा आम् लेखनीयं लेखनीयम् एतत्तु दिस् नाट् L1 just listen here and then you need to write down and keep it here. Janami, we're all 30 plus people here, but still we need to pay, try to remember things. हाँ लिखन्तु लिखन्तु चक्र महोदय पुनः वदतु सम्पूर्णवाक्यं क्रियापदं कर्तृपदम् अनुसरति पुरुषे वचने च। हाँ इति सम्पूर्णम् अस्तु वा नीरज महोदय द्वितीयं लक्षणं कर्तरिप्रयोगस्य कर्तृपदं प्रथमा विभक्तौ भवति। दीप्ति भगिनी तृतीयं लक्षणं कर्तरिप्रयोगे कर्मपदं द्वितीया विभक्तौ भवति। सम्यक् देवशीष कर्मणि प्रयोगस्य प्रथमं लक्षणं क्रियापदं कर्मपदम् अनुसरति पुरुषे वचने च। सबिहा भगिनी कर्मणि प्रयोगस्य द्वितीयं लक्षणं कर्तृपदं तृतीया विभक्तौ भवति। उत्तमं ज्योति भगिनी तृतीयं लक्षणं कर्मणि प्रयोगस्य कर्मपदं प्रथमा विभक्तौ भवति। सम्यक् चन्दा भगिनी भावे प्रयोगस्य प्रथमं लक्षणं म्यूट् मध्ये अस्ति न जानामि न जानाति वक्तव्यं न जानामि न स्मरामि पुनः वदतु इति when I ask you guys, you need to say without hesitating. If you think that, oh, if I ask, somebody else will make fun of me, or what will Govinda think? No, tatha na karaniyam. If you do not understand, raise your hand. अथवा पुनः वदतु इति वक्तव्यं माया भगिनी क्रियापदं प्रथमपुरुषे एकवचने भवति। लिखतु चंदा भगिनी क्रियापदं सर्वदा प्रथमपुरुषे एकवचने भवति। अत्र लेखितुं शक्नुमः चक्रमहोदय भवतः तत्र परस्मैपदी आत्मनेपदी अत्र लेखितुं शक्नुमः क्रियापदं प्रथमपुरुषे एकवचने आत्मनि रूपं प्राप्य भवति। आत्मनेपदी रूपमेव तत्र किल। दिनेश महोदय द्वितीयं लक्षणं किम्? कर्तृपदं तृतीया विभक्तौ भवति। सम्यक् अवगतं। तत्र तु कर्मपदमेव नास्ति। अवगतवन्तः वा अष्टलक्षणानि? सर्वे लिखितवन्तः वा? आम् चन्दा भगिनी लिखितवती? अहं बहु मन्दं लिखामि। चिन्ता अस्ति लिखतु चिन्ता अस्ति परन्तु अष्टलक्षणानि कर्तरिप्रयोगस्य त्रीणि लक्षणानि कर्मणि प्रयोगस्य त्रीणि लक्षणानि अनन्तरं भावे प्रयोगस्य लक्षणद्वयम् आहत्य अष्टलक्षणानि अस्तु वा? आम् अस्तु इदानीं किं कुर्मः तत्र भवन्तः भवतां समीपे तत्र अस्माकं L1 हैंडआउट अस्ति वा? L1 अस्ति? अस्तु ततः 10 क्रियापदानि वयं स्वीकुर्मः। 10 क्रियापदानि लट् लकारे वर्तमानकाले 10 वाक्यानि लिखामः। 10 वाक्यानि लिखित्वा तेषां परिवर्तनं कुर्मः कर्मणि प्रयोगे कर्मणि वा भावे वा। तत्र भवन्तः किं कुर्वन्तु मिक्स् एण्ड् मैच् इति भवति किल। इत्युक्ते 10 क्रियापदानि तत्र प्रायः 5 वा 6 सकर्मकधातूनां 4 वा 5 वा अकर्मकधातूनां। प्रथमं तु कर्तरिप्रयोगे वाक्यं परिवर्तनं कर्मणि प्रयोगे अथवा भावे प्रयोगे। अवगतवन्तः वा? इदानीं 6:47 अस्ति। भवतां कृते अहं 10 मिनिट्स् ददामि। लिखन्तु। लिखित्वा पुनः वयं
अनुवर्तयामः वर्गम्। अवगतवन्तः किल? तत्र दश क्रियापदानि चिन्वन्तु। केचन सकर्मक धातूनां क्रियापदानि, केचन कानिचन अकर्मक धातूनां क्रियापदानि, कर्तरि प्रयोगे वाक्यानि, अनन्तरं कर्मणि अथवा भावे प्रयोगे परिवर्तनम्। पुनरेकवारं वदतु महोदय। हा, सो वयं कुर्मः, एकैकवाक्यं वदामः, तस्य परिवर्तनमपि वदामः, अस्तु वा? शिवमहोदय, भवतः प्रथमवाक्यं किम्? बालकः गच्छति, बालकेन गम्यते। हा, इतः परं सकर्मकः धातुः अस्ति चेत् तत्र कर्मपदमपि योजयामः। पदत्रयस्य वाक्यं भवतु। बालकः कुत्र गच्छति? शालां गच्छति। तथा बालकेन शाला गम्यते। नो चेत् तत्र किं भवति? इदानीमेव आरब्धवन्तः प्रयोगविषये। यदा वयं सकर्मकः धातुः कर्मपदं न योजयामः कर्तरिप्रयोगे, तदा गच्छतकाले अस्माकं भ्रमः भवति, कर्मणि प्रयोगः भावे प्रयोगः कः भेदः इति। अवगतम्? सो तदर्थमेव आरम्भे यदा भवन्तः सर्वं जानन्ति, तद् इदानीं न, तद् प्रायः अहं चिन्तयामि वर्षद्वयानन्तरं तद्भवति भवतां कृते। तावत्पर्यन्तं भवतां प्रयोगविषये इतोपि शैशवावस्थायामेव भवन्ति भवन्तः। टेक्स् अबौट् 2 years to understand प्रयोग सम्यक् रीत्या। हाँ, लिखन्तु तत्र एकं प्रयोगविस्तरः इति पुस्तकं क्रीणन्तु आन्लैन् माध्यमेन। प्रयोगविस्तरः भवतां केन्द्रस्य समीपे पुस्तक आपणः अस्ति संस्कृतभारत्याः, तत्र गत्वा क्रेतुं शक्नुवन्ति। नो चेत् आन्लैन् माध्यमेन क्रीणन्तु। प्रयोगविस्तरः इति उत्तमं पुस्तकम्। अस्तु वा? अस्तु। सो बालकः शालां गच्छति। कर्मणि प्रयोगे किं वाक्यं शिवमहोदय? बालकेन शाला गम्यते। शाला गम्यते। हाँ, सम्यक्। सारणीकर महोदय। बालकः फलं खादति। बालकेन फलं खाद्यते। सम्यक्। चक्रमहोदय। राजा प्रजान् निन्दति। प्रजाः इति तत्र आकारान्त स्त्रीलिङ्गशब्दः नित्यबहुवचने, पुल्लिङ्गे न भवति, प्रजाः इत्येव। अस्तु महोदय। राजा प्रजाः निन्दति, राज्ञा प्रजाः निन्द्यन्ते। अनन्तरमपि सम्यक् एव, उत्तमं वाक्यमेव, परन्तु किञ्चित् पासिटिव् लिखामः। किमर्थं राजा तथा? अहं षड् वाक्यानि अपि लिखितवान्, एकमेव। अस्तु अस्तु, चिन्ता नास्ति। अनन्तरम् आरम्भे किं कुर्वन्तु? सत्यं महोदय अपि सम्यक् एव कृतवान्, हलन्तशब्दस्य रूपं तत्र स्वीकृतवान्। परन्तु आरम्भे भवन्तः यावत्पर्यन्तं प्रयोगविषये दृढीकरणं न भवति तावत्पर्यन्तं रामः, सीता, जानकी, वाहनम् इत्युक्ते किम्? अकारान्त पुल्लिङ्गः, आकारान्त स्त्रीलिङ्गः, ईकारान्तः स्त्रीलिङ्गः, अकारान्त नपुंसकलिङ्गः। चतुर्षु शब्देषु एव भवन्तु भवन्तः, बहिर्मा गच्छन्तु। यदा प्रयोगविषये comfort zone come out of comfort zone. प्रथमं तु कम्फर्ट् जोन् प्राप्तव्यं किल? कम्फर्ट् जोन् प्राप्य अनन्तरं कम्फर्ट् जोन् तः बहिर्गन्तव्यं। यदि कम्फर्ट् जोन् एव न प्राप्तवन्तः, अहं बहिर्गच्छामि, बहिर्गत्वा किं कुर्वन्ति? एवं भवति। प्रजाः न जानीमः वयं,
आकारान्त स्त्रीलिङ्गशब्दः इति न जानीमः नित्यबहुवचने इति यत् जानीमः तद् कुर्मः आरम्भे अनन्तरमेव यत् न जानीमः तत्र गच्छामः अवगच्छन्ति वा मीन् सर्वदा कम्फर्ट् जोन् बहिः एव न भवितव्यं प्रथमं कम्फर्ट् जोन् किम् इति जानीमः अस्माकं तद् अस्माकं कम्फर्ट् जोन् अस्ति अधुना रामः सीता जानकी वाहनं सत्यं वयं पठितवन्तः हलन्तशब्दानाम् अजन्तशब्दानां सर्वं पठितवन्तः आरम्भे चतुर्णां शब्दानां रूपाणि नूतनं किमपि पठामः किल इदानीं तु प्रयोगः इति नूतनः विषयः तदर्थमेव यत् सम्यक् जानीमः तद् स्वीकृत्य एतत् पठामः सम्यक् रीत्या यदा किञ्चित् दृढीकरणं भवति तेन किञ्चित् बहिर्गच्छामः इकारान्तः पुल्लिङ्गः इकारान्तः स्त्रीलिङ्गः उकारान्तः पुल्लिङ्गः उकारान्तः स्त्रीलिङ्गः तथा तेन स्टेप बाय स्टेप तत् जानीमः सभी चंदा भगिनी शिक्षकः मां तर्जयति अहं शिक्षकेन तर्जयते शिक्षकः मां तर्जयति शिक्षकेन अहं तत्र किं करणीयं तर्जयते तत्र तु तर्जयति इति अस्ति तो तर्हि यथा चक्रमहोदयः तत्र उक्तवान् किल निन्दति सुलभं निन्द्यते इति निन्द्ये इति भवति तर्जये इति भवति अहं तर्जये न तर्जये तर्जये न तर्ज्ये इति भवति तर्ज्ये इति भवति तर्ज्ये यकारः जकारः तर्जे रेपः अनन्तरं जकारः यकारः एकारः तर्ज्ये इति भवति पुनः अत्र किम् अस्ति सम्यक् एव अहम् इति पुनः औट्सैड् द कम्फर्ट् जोन् परन्तु तत् न जानीमः वयं तदर्थमेव तत्र न गच्छामः पुनः वयं सर्वदा प्रथमपुरुषे भवामः प्रथमम् अनन्तरम् उत्तमपुरुषं गच्छामः अस्तु वा सो प्रयोगविषयः इति पुनः वदामि प्रयोगविषयः इति नूतनविषयः नूतनविषयम् इदानीं पठामः यदा कदापि नूतनं विषयं पठामः तदा किं कुर्मः पूर्वं सम्यक् रीत्या जानीमः किल तानि एव पदानि तानि एव उदाहरणानि तथा अवगतम् एकवारं तत्र किञ्चित् तत्र किं वदामः सम्यक् रीत्या जानीमः दृढीकरणं भवति तत्र चिन्ता नास्ति कोऽपि पुरुषः भवतु प्रथमपुरुषे भवतु द्वितीय मध्यमपुरुषे भवतु उत्तमपुरुषे वा भवतु देवशीषः भक्तः देवं पूजयति भक्तेन देवः पूज्यते पूज्यते सम्यक् सबिहा भगिनी देवः जनान् रक्षति देवेन जनाः रक्ष्यन्ते उत्तमं ज्योति भगिनी सीता रामं पश्यति सीतया रामः दृश्यते सम्यक् माया भगिनी लीला हसति लीलया हस्यते सम्यक् दिनेश महोदय इदानीं तु माया भगिनी गेर् परिवर्तनं कृतवती इत्युक्ते इतः परं तत्र अकर्मकधातूनामेव प्रयोगः भवति इत्युक्ते कर्तरिप्रयोगः भवान् लिखितवान् वा यथा हसति तथा अन्यत् किमपि क्रियापदं दिनेश महोदय अहं गृहकार्यं लिखामि लिखामि इति सकर्मकः भवति अकर्मकः धातु रमेशः आपणं गच्छति गच्छति इति सकर्मकः धातुः अकर्मकः धातुः
हम सर्वे सकर्मक अहं किम् उक्तवान् न श्रुतवन्तः भवन्तः। अहं किम् उक्तवान् 10 क्रियापदानि, तत्र कानिचन क्रियापदानि सकर्मकधातूनां, कानिचन क्रियापदानि अकर्मकधातूनाम् इति उक्तवान्। शृण्वन्तु। कुन्वर् फलं पतति फलेन पत्यते। फलं पतति, पतति इति पत् इति धातुः अकर्मकधातुः। नीरज महोदय। उपविशन्ति जनैः उपविश्यते। उपविश्यते, सम्यक्। जनाः उपविशन्ति, जनैः उपविश्यते। पुनः प्रथमपुरुषे एकवचने एव रूपं तत्र। दीप्ति भगिनी। अश्वाः धावन्ति, अश्वैः धाव्यते। धाव्यते, सम्यक्। अत्रापि तथैव प्रथमपुरुषे एकवचने एव रूपं। कृष्ण महोदय। पिता पचति चित्रे पच्यते। पुनः वदतु। पिता पचति चित्रे पच्यते। न श्रुतवान्, किञ्चित् उच्चैः वदति वा? एकनिमिषं महोदय, श्रूयते वा? इदानीं श्रूयते, सम्यक् श्रूयते। इदानीं वदतु। पिता पचति चित्रे पच्यते। पिता वा? पिता। पचति वा? आम् महोदय। पिता पित्रेण, पित्रा। पुनः वदामि, भवतः सर्वान् वदामि। You should be within the comfort zone right now. Do not think about going outside the comfort zone. Ramah, Sita, Janaki, Vahanam, Mata, Pita, Anantaram. Yada kadapi नूतनं विषयं भवन्तः पठन्ति, तदा यत् जानन्ति किल ततः आरम्भं कुर्वन्तु। यत् न जानन्ति तत्र मा गच्छन्तु। भवन्तः ऋकारान्त पितृशब्दस्य रूपाणि न जानन्ति सम्यक् रीत्या। जानन्ति वा भवन्तः? सर्वे जानन्ति वा? न जानन्ति। तर्हि कथं? यदा यत् न जानन्ति तत्र मा गच्छन्तु आरम्भे। यत् जानन्ति तस्य उपयोगं कृत्वा वाक्यानि कुर्वन्तु, वाक्यानि वदन्तु, वाक्यानि रचयन्तु, वाक्यानि लिखन्तु। अनन्तरमेव यत् न जानन्ति तस्य प्रयोगं कुर्वन्तु। अवगच्छन्ति वा यत् वदामि? इदानीं कोऽपि जनः अन्नं पक्तुमेव न जानाति, तर्हि करोति, परन्तु कदाचित् किञ्चित् तण्डुलान् अधिकान् तत्र योजयति, अथवा जलम् अधिकं योजयति, अथवा किञ्चित् शीघ्रमेव तत्र उष्णीकरणं स्थगयति इत्यादिकं। तर्हि कथं वा सः पलाव् कुर्यात्? कथं वा सः वाङ्गीबात् कुर्यात्? प्रथमं सः अन्नं पचतु सम्यक् रीत्या, अनन्तरमेव अन्यत् किल। तथैव भवन्तः पाठयन्ति किल भवतः बालान्। Right? This is how you teach, right? At home, first cook, then how to cook rice first, and then only go to doing palav, biryani, किं तद् प्रथमं किमस्ति? नूतनः विषयः भवति चेत् प्रथमं यं विषयं वयं जानीमः ततः आरम्भं कुर्मः, अस्तु वा? सो प्रयोगविषये इतः परं इत्युक्ते सत्यम्, अहमपि उदाहरणरूपेण अन्यानि उदाहरणानि वदामि, सूचयामि इत्यादिकं, तदा सः भिन्नः विषयः। परन्तु यदा भवन्तः, अहं वदामि कुर्वन्तु इति, तदा भवन्तः केवलं रामः, सीता, जानकी, वाहनं, चत्वारः शब्दाः एव तेषामेव रूपाणि स्वीकृत्य कुर्वन्तु, अस्तु वा? तत्र प्रथमपुरुषे एव भवतु, अहम् इति अनन्तरम्। अस्तु, इदानीम् अवशिष्टे समये तत्र किञ्चित् अग्रे किम् इति चिन्तयामः। सो तत्र किम् आसीत्? एकः प्रश्नः। कः प्रश्नः भगिनि? सो एताः रुदन्ति, that becomes एताभिः रुद्यते। सम्यक्, उत्तमं, सम्यक् सम्यक्।
रोदिति इति रुदिति धातुः अकर्मकः धातुः सम्यक् एताः रुदन्ति एताभिः रुद्यते सम्यक् धन्यवादः उत्तमम् तत्र सर्वनामविषये अपि गच्छामः तदपि करणीयम् इदानीं भगिनी सर्वनामविषये सूचितवती इति कृत्वा तदेव वयं स्वीकुर्मः अस्तु वा तर्हि तत्र एकवारम् अत्र पुनः पश्यामि किमस्ति कर्तरि कर्मणि भावे प्रयोगाणां परिचयः पुनः स्मरणं च अभवत् अभ्यासः करपत्रे तत्र तु कर्तरि कर्मणि भावे प्रयोगानां लटि लुटि लोटि लङि विधिलिङ्गि वो पञ्चलकारेषु अस्ति अस्तु पञ्चलकारेषु कुर्वन्तः भवामश्चेत् समयः गच्छति तर्हि एवं कुर्मः इदानीं भवन्तः चन्दा भगिनी तत्र पुनः गियर् चेञ्ज् कृतवती अस्ति भवन्तः किं कुर्वन्ति इदानीं रामः सीता जानकी वाहनं तद्विहाय वयं किं कुर्मः तदेव भवतु परन्तु तत्र सः रामः सा जानकी सा सीता तत् वाहनम् इति तत्र एकं विशेषणपदं योजयामः सर्वनामविशेषणपदं योजयामः योजयित्वा कर्तरिप्रयोगे वाक्यं कुर्मः अनन्तरं कर्मणि अथवा भावे प्रयोगे तस्य परिवर्तनं कुर्मः अवगतवन्तः वा यत् वदामि उदाहरणं सः रामः फलरसं पिबति इदानीं प्रयोगपरिवर्तनं कुर्वन्तु सः रामः फलरसं पिबति तेन रामेण फलरसं फलरसः रसः इति पुल्लिङ्गे भवति फलरसः पीयते इति भवति पिब्यते न पीयते पा इति तत्र धातुः परन्तु पीयते इति तत्र किं भवति रूपं भवति पीयते इति सः रामः एकमेव फलरसं न पिबति सः आम्रफलरसं पिबति नारिकेलरसं पिबति सेव्यफलं तस्य रसं पिबति एवं रसान् पिबति सः रामः फलरसान् पिबति येन रामेण फलरसाः पीयन्ते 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 पीयते पीयन्ते पीयते पीयते पीयन्ते इति भवति अस्तु वा इदानीं तथैव सर्वनाम विशेषणपदं युक्तम् एकं वाक्यं वदतु तदेव शेष भवान् वदतु इदानीं रामः इति अभवत् सीता इति भवतु सा सीता हसति सा प्रथमं तु कर्मणि प्रयोगे कुर्मः अनन्तरं तत्र भावे प्रयोगविषये चिन्तयामः सा सीता विद्यालयं गच्छति सा सीता विद्यालयं गच्छति चक्रमहोदय आया सीतया विद्यालयं गम्यते विद्यालयः इति पुल्लिङ्गे विद्यालयः गम्यते विद्यालयः गम्यते अस्तु वा तया सीतया विद्यालयः गम्यते सम्यक् ज्योति भगिनी एकं वाक्यम् इदानीं जानकी भवतु सा जानकी स्वर्णमृगं पश्यति सा जानकी स्वर्णमृगं पश्यति माया भगिनी तया जानक्या स्वर्णमृगः दृश्यते सम्यक् स्वर्णमृगः इति मृगः इति रामः तथा भवति सम्यक् उत्तमं पुनः सः
गर्द न इदानीं तु वाहनं तत् वाहनं तत् वाहनं नगरं गच्छति। तत् वाहनं नगरं गच्छति। नीरज महोदय। तेन वाहनेन नगरं गम्यते। सम्यक्। नगरम् इति नपुंसकलिङ्गपदं, तदर्थं नगरं नगरमेव, नगरं गम्यते। उत्तमम्। सो अवगतवन्तः किल? इदानीं किं कुर्मः? अत्र इतोपि एकं किञ्चित् योजयामः। इदानीं सः रामः इति मास्तु। रामः तं फलरसं पिबति। रामः तं फलरसं, सः फलरसः तं फलरसं पिबति। किं भवति? परिवर्तनं। रामेण सह फलरसः पीयते। रामेण सह फलरसः पीयते। सारणिकर महोदय, तत्र सीता इति भवतु। सीता किं कृतवती? अस्माकं उदाहरणवाक्ये पूर्वं कोऽपि स्मरति वा? ओके। सीता रामं पश्यति। तं रामं पश्यति इति वदतु। ओके। सीता तं रामं पश्यति। सम्यक्। चन्दा भगिनी परिवर्तनं करोतु। सः रामः सः नास्ति, रामः एव। सः नास्ति, विशेषणं नास्ति। पुनः वदतु सारणिकर महोदय। सीता तं रामं पश्यति। So सीतया सह not सह राम सह रामः। एकक्षणं सारणिकर महोदय पुनः वदतु। चन्दा भगिनी शृणोतु। सारणिकर महोदयः कर्तरि प्रयोगे वाक्यं वदति, भवती प्रयोगपरिवर्तनं करोतु। कर्तरि प्रयोगतः कर्मणि प्रयोग परिवर्तनम्। अस्तु वा? शृणोतु सम्यक् रीत्या। एकक्षणं। सारणिकर महोदय। सीता तं रामं पश्यति। Okay, I thought I was okay. So सः रामः नास्ति। एकक्षणं सम्यक् एव भवती प्रायः सम्यक् एव चिन्तयन्ती अस्ति। इदानीं महोदय, सारणिकर महोदय किं करोति? पदशः वदति, एकैकं पदं वदति। भवती तत्तत् परिवर्तनं करोतु। अस्तु वा? प्रथमं पदं किं महोदय? सीता। सो सीतया। सारणिकर महोदय भवान् वदतु। सीता वदतु। सीता। पर्याप्तं। चन्दा भगिनी। सीतया। सीतया। इदानीं भवान् द्वितीयं तृतीयं पदं वदतु सारणिकर महोदय। तं रामं। सः रामः। क्रियापदं किं वदतु सारणिकर महोदय। पश्यति। दृश्यते। सम्यक्, तावदेव। But normally you put the prathama vibhakti in the front. So no, तथा किमपि नास्ति, तथा किमपि नास्ति। You can't change the, you don't have to change the order. No, तथा कोऽपि नियमः नास्ति। सीतया सह रामः दृश्यते। उत्तमं वाक्यं। सः रामः सीतया दृश्यते इत्येव लेखनीयमिति नास्ति। लिखति चेत् सम्यक् एव, परन्तु तद् न आवश्यकम्। इदानीं किम् अस्ति अस्माकं, पुनः तदेव वदामि, आरम्भे यदा नूतनं विषयं वयं पठामः किल, तदा अस्माकं स्कोप् किञ्चित् न्यूनं भवतु। सो यथा अस्ति तथा। सीता सीतया, तं रामं सः रामः पश्यति दृश्यते। अस्तु वा? किञ्चित् प्रयोगविषये अवगच्छामः, तदा सः वदति सीता तं रामं पश्यति, वयं वदामः सः रामः सीतया दृश्यते इति। चिन्ता नास्ति। अवगतम्? आरम्भे यथा अस्ति तथा। अस्तु, सम्यक्। दिनेश महोदय, इदानीं
तं रामम् अभवत् इदानीं तादृशमेव अन्यत् किमपि वदतु यत्र कर्मपदस्य यथा योग्यं तत्र सर्वनामविशेषणं भवति तथा सः सः रमेशः आपणं गच्छति सः रमेशः आपणं गच्छति किञ्चित् परिवर्तनं सः रमेशः मास्तु रमेशः तम् आपणं गच्छति इति अवगतम् रमेशः तम् आपणं गच्छति रमेशः तम् आपणं गच्छति दीप्ति भगिनी रमेशेन तत् आपणं गम्यते आपणः इति रामः सः आपणः गम्यते अस्तु वा सः आपणः गम्यते शिवमहोदय एकं वाक्यं भिक्षुकः नगरम् अटति अटति इति क्रियापदं परन्तु अट इति धातुः अकर्मकः तदर्थमेव नगरं न भवति नगरे अटति इति भवति परन्तु इदानीं तु अकर्मकधातूनां मास्तु किमर्थं भावे प्रयोगम् अनन्तरं पश्यामः कर्तरि प्रयोगे कर्मणि सकर्मकधातूनां प्रयोग तद् कर्तरि प्रयोगः भवति अवगच्छन्ति किल भवन्तः चलति चलति अटति भ्रमति चरति इत्यादीनि क्रियापदानि तत्र अकर्मकधातुः अस्ति तत्र सकर्मकः नास्ति गच्छति तद् सः सकर्मकः धातुः शिवमहोदय रामः नगरं गच्छति नगरम् अभवत् अन्यत् किमपि योजयतु तदेव मास्तु भिन्नं वाक्यं विद्यालयं गच्छति अस्तु रामः तत्र विद्यालयम् अस्ति किल तत्र विशेषणं योजयतु सर्वनामविशेषणं रामः तं विद्यालयं गच्छति भवन्तः अवगच्छन्ति किल सर्वनामविशेषणम् इत्युक्ते किम् इति अवगच्छन्ति वा न वा इत्युक्ते रामः रामम् इति द्वितीया विभक्तौ भवति तर्हि तं सः तं तथा अवगतं विशेषणविशेष्यभावः भवन्तः पठितवन्तः सन्ति द्वितीय शिबिरे द्वितीयस्तरीयवर्गे अस्तु कृष्णमहोदय शिवमहोदय पुनः वदतु भवतः वाक्यं किं कृष्णमहोदय परिवर्तनं करोति रामः तं विद्यालयं गच्छति कृष्णमहोदय रामः तं विद्यालयं गच्छति रामेण सः विद्यालयः गम्यते सम्यक् सः विद्यालयः तत्र पुल्लिङ्गपदम् अवगतवन्तः किल सो एवं तत्र वयं कर्तरिप्रयोगे वाक्यानि सकर्मकधातूनां तस्य परिवर्तनं कृतवन्तः कर्मणि प्रयोगे तद् इदानीं किञ्चित् अवगच्छामः सो भवन्तः किं कुर्वन्तु अस्मिन् सप्ताहे अस्माकं क्रियापदकोष्ठकम् अस्ति किल प्रथमस्तरीय क्रियापदकोष्ठकं तत्र तु प्रायः 40 क्रियापदानि सन्ति पठति गच्छति क्रीडति इत्यादिकं यत्र यत्र अकर्मकः धातुः अस्ति तद् मास्तु क्रीडति मास्तु रोदिति मास्तु निन्दति मास्तु धावति मास्तु उपविशति मास्तु उत्तिष्ठति मास्तु हसति मास्तु रोदिति मास्तु
तानि क्रियापदानि विहाय अन्यानि क्रियापदानि सकर्मकधातूनां तानि क्रियापदानि स्वीकृत्य भवन्तः कर्मपदमपि योजयित्वा तत्र प्रायः अहं चिन्तयामि 30 प्रायः क्रियापदानि सकर्मकधातूनां क्रियापदानि स्युः प्राबब्लि 30 28 to 30 वा अथवा 30 ± 2 इति चिन्तयामः। तानि क्रियापदानि भवन्तः लिखन्तु। अनन्तरं कर्मणि प्रयोगे तेषां परिवर्तनं कुर्वन्तु। अस्तु वा? प्रथमगृहपाठः लिखितवन्तः वा? प्रथमगृहपाठः कः? कति वाक्यानि? कर्मकधातूनां इदानीं चन्दा भगिनी क्रियापदकोष्ठकमस्ति वा? L1 हैण्डौट् अस्ति, तत्र परन्तु पेज् कति 5 and 6 अस्ति किल? पेज् 5 and 6 तत्र आम्। आहत्य 40 क्रियापदानि सन्ति, 40 सन्ति। वयं कति वाक्यानि? तदेव उक्तवान्। तत्र अकर्मकधातूनां क्रियापदानि भवन्ति किल? हसति, रोदिति, धावति, तानि मास्तु, मा सन्तु। अन्यानि अवशिष्टानि इत्युक्ते प्राबब्लि 28 to 30 भवन्ति। अवगतं? 30 वाक्यानि लिखन्तु। अवगच्छति वा? अवगतम्। 30 वाक्यानि कर्मणि कर्तरि प्रयोगे परिवर्तनं कर्मणि प्रयोगे। अस्तु वा? सो इत्युक्ते आहत्य अबौट् 60 वाक्यानि। अवगतं? यदा वाक्यं लिखन्ति बालकः गच्छति न, बालकः विद्यालयं गच्छति इति तत्र कर्मपदमपि भवतु। तेन बालकेन विद्यालयः गम्यते इति भवति। अस्तु वा? तत्र किं कुर्वन्तु? प्रथमं तु एतत् कुर्वन्तु पाठे। द्वितीयगृहपाठः तत्र किं कुर्वन्तु? तानि एव वाक्यानि इदानीं तु भवन्तः वाक्यानि लिखितवन्तः सन्ति किल? 30 वाक्यानि कर्तरि प्रयोगे, 30 वाक्यानि कर्मणि प्रयोगे। भवतां पुरतः वाक्यानि सन्ति। उदाहरणं बालकः विद्यालयं गच्छति इति अस्ति। तत्र किं कुर्वन्तु? वचनपरिवर्तनं कुर्वन्तु। कथं? बालकाः विद्यालयं गच्छन्ति। मा लिखन्तु, केवलं तद् वाक्यमस्ति भवतां, तत्रैव वचनपरिवर्तनं कृत्वा वदन्तु। अत्र बालकः विद्यालयं गच्छति इति वाक्यं लिखितवन्तः। इदानीं भवन्तः द्वितीय अभ्यासार्थं बालकाः विद्यालयं गच्छन्ति, अनन्तरं तस्य एव परिवर्तनं कुर्वन्तु। अदृष्ट्वा बालकैः विद्यालयः गम्यते इति। अवगतवन्तः वा? अवगतवन्तः वा? अनन्तरं तथैव इदानीं कुर्वन्तु। तृतीय अंशः तत्र बालकः विद्यालयं गच्छति इति अस्ति। तत्र विद्यालयम् इति अस्ति किल? तत्र किमपि विशेषणं योजयन्तु। किमपि विशेषणम्। उत्तमं विद्यालयं गच्छति, तं विद्यालयं गच्छति, दूरस्थं, दूरे समीपे नास्ति, दूरस्थं विद्यालयं गच्छति, तथा किमपि योजयन्तु। योजयित्वा परिवर्तनं कुर्वन्तु। बालकः दूरस्थं विद्यालयं गच्छति, बालकेन दूरस्थः विद्यालयः गम्यते इति। अवगतवन्तः वा? एवं 3 पार्ट्स्। प्रथमभागः, द्वितीयभागः, तृतीयभागः। केवलं प्रथमभागं लिखन्तु कर्तरि प्रयोगे, कर्मणि प्रयोगे। द्वितीयभागं, तृतीयभागं च तत्र प्रथमभागस्य वाक्यं पठित्वा तत्तेव परिवर्तनं कुर्वन्तु। लेखनस्य आवश्यकता नास्ति। अवगतम्? किमर्थं लेखनस्य आवश्यकता नास्ति इत्युक्ते लिखन्ति चेत् लेखनाभ्यासः अनन्तरं पठनम् एकरीत्या भवति। यत् पठितं, यत् लिखितवन्तः
पठित्वा तत्र परिवर्तनं कुर्वन्ति किल मनसि, तद् भिन्नप्रकारेण अभ्यासः भवति तस्य। सर्वं लिखित्वा वदन्ति चेत् उपयोगः नास्ति, नो यूस्, जस्ट् रैटिङ्ग् एण्ड् देन् रैटिङ्ग्। किञ्चित् लिखन्तु, लिखितं परिवर्तनं कुर्वन्तः पठन्तु, अस्तु वा? अस्तु, तर्हि अत्र विरमामः। 7:33 अभवत्। कोऽपि प्रश्नः एतावत्पर्यन्तं यत् वयम् अद्य पठितवन्तः? अहं कदाचित् किञ्चित् किं वदामि, दृढतया वदामि, एवं करणीयं, तथा कुर्वन्तु इति। कदाचित् तथा चक्रमहोदय उक्तवान् अथवा सबिया भगिनी उक्तवती, तर्जनं निन्दनम् इव भवति। परन्तु भवन्तः चतुर्थे स्तरे सन्ति, भवन्तः तत्र ग्राजुयेट् स्कूल् गत्वा तत्र प्रोफेसर् जनाः ओ एवं करोति इति तत्र वदन्ति चेत् उपयोगः नास्ति। भवन्तः तस्मिन् स्थाने भवितुम् इच्छन्ति चेत् तद् भवति एव, चैलेंज भवति एव, अवगतं? सो भवन्तः अन्यथा मा चिन्तयन्तु, गोविन्दः किमर्थम् एवं करोति इति। अस्तु, तर्हि वयम् अत्र मङ्गलश्लोकम् उक्त्वा समापयामः। देवशीष, सर्वे भवन्तु सुखिनः इति वदति वा? आम् महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। अस्तु, शुभरात्रिः। पुनः वयम् अग्रिमे सप्ताहे मिलामः, अस्तु वा? शुभरात्रि। धन्यवादः। धन्यवादः।